यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं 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 संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं विकृतनखमुखं चोर्ध्वरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटितनुतं तीक्ष्णदंष्ट्राकरालं घं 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 घोषघोषं गगगघटितं गर्जरं घोरनादं कं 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 कालपाशं धृकधृकधृकितं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धूं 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 धूम्रवर्णं स्फुटविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनिगतं ताम्रनेत्रं करालं नं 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 नग्नभूतं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुमेघं नतजनसदयं ब्रह्मसारं परन्तं खं कं कं खड्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चलचलचलिताच्चालितं भूमिचक्रं मं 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 वायुरूपं प्रणमत सततं भैरवं क्षेत्रपालं शं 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 शङ्खहस्तं शशिगरधवलं मोक्षसम्पूर्णतेजं मं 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 महान्तं कुलमुकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं किलिकिलिकिलितं बालकेलिप्रदानम् अं मं अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं खं कं खड्गभेदं विषममृतमयं कालकालं करालं क्षं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यबाणं हौं हौं हं हौंकारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 बाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धयोगं सकलगुणमुखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयनं चन्द्रसूर्याग्निनेत्रम् ऐमैमैम् ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रौं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 हंसगानं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटाबन्धबन्धाग्रहस्तं टं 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 कारनादं त्रिदशलटलटं कामगर्वापहारं बुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम् इत्येवं कामयुक्तं प्रपठति निगतं भैरवस्याष्टकं यो निर्विघ्नं दुःखनाशं सुरभजहरणं डाकिनी शाकिनीनां नश्येद्दिव्याग्रसर्पो हुतवः सलिले राजशंशस्य शून्यं सर्वानश्यन्ति दूरं विबुधकिति वृषं चिन्तनात् सर्वसिद्धिं भैरवस्याष्टकविदं षण्मासं यः पठेन्नरः सगादिपरमं स्थानं यत्र देवो महेश्वरः सिन्धूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम् नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमो रुद्रबालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्